नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ओम शन्नो मित्रश्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। श्रीगुरुभ्यो नमः। तैत्तिरीयोपनिषदः ब्रह्मानन्दवल्याः अष्टमः अनुवाकः अद्य आरभ्यते। भीषास्माद्वातः पवते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति सैषानन्दस्य मीमांसा भवति युवा स्यात् साधु युवाध्यायकः आशिष्ठो दृढिष्ठो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः ते ये शतं मानुषा आनन्दाः स एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं मनुष्यगन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं देवगन्धर्वाणामानन्दाः स एकः पितॄणां चिरलोकलोकानामानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं पितॄणां चिरलोकलोकानामानन्दाः स एक आजानजानां देवानामानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतमाजानजानां देवानामानन्दाः स एकः कर्मदेवानां देवानामानन्दः ये कर्मणा देवानपीयन्ति श्रोत्रियस्य चाकामः तस्य ते ये शतं कर्मदेवानां देवानामानन्दाः स एको देवानामानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं देवानामानन्दाः स एक इन्द्रस्यानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतमिन्द्रस्यानन्दाः स एको बृहस्पतेरानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं बृहस्पतेरानन्दाः स एकः प्रजापतेरानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं प्रजापतेरानन्दाः स एको ब्रह्मण आनन्दः श्रोत्रियस्य चाकामः तस्य। तत्र पूर्वं तत्र भयादेव हेतोः ब्रह्मणः अस्तित्वं प्रसादितं तेनैव हेतुना इदानीं प्रकारान्तरेण ब्रह्मणः अस्तित्वं प्रसाद्य सर्वेषामपि लौकिकानाम् आनन्दानां मूलं किञ्च आनन्दस्य अत्युत्कृष्टत्वं ब्रह्मानन्दस्य इति प्रतिपादनाय अयमनुवाकः आरब्धः। तत्र आदिमः मन्त्रः भवति भीषास्माद्वातः पवते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति सैषानन्दस्य मीमांसा भवति इति। तत्र भीषा भयेन भीः भयं भीषा भयेन अस्मात् वातः पवते अस्मात् नाम यत् प्रकृतं ब्रह्म तस्मात् नाम तस्य ब्रह्मणः भयेन इत्यर्थः। प्रकृतात् ब्रह्मणः
भयेन वातः पवते। वातः नाम वायुः। वायुः वाति नाम अस्य ब्रह्मणः भयेनैव वायुर्वाति। भीषा उदेति सूर्यः। अस्य ब्रह्मणः भयेनैव सूर्यः उदेति, प्रतिदिनम् उदेति, अस्तं गच्छति, उदेति। काले काले तत्तत् कर्तव्यं कुरुते इत्यर्थः। अनन्तरं भीषा अस्मादग्निश्चेन्द्रश्च। अस्य भीषा भयेनैव अग्निश्च इन्द्रश्च स्वस्वकार्यम् अनुतिष्ठतः इत्यर्थः इति योजनीयम्। अग्निश्चेन्द्रश्च स्वस्वकार्यम् अनुतिष्ठतः अस्य भयेनैव। मृत्युर्धावति पञ्चम इति। पञ्चमः मृत्युः अर्थात् अत्र उक्तेषु वातः उक्तः, सूर्यः उक्तः, अग्निश्च इन्द्रश्च उक्तौ, ततः परं पञ्चमः पञ्चसङ्ख्यापूरकः यः मृत्युः यमः सः धावति। धावति नाम यः आयुषः वर्तते तम् इत्यर्थः। तं प्रति समाप्तायुषः प्रति यः समाप्तायुः वर्तते तं प्रति धावति। अर्थात् मृत्युः कार्यं किमस्ति? यस्य आयुः समाप्तं वर्तते तस्य ग्रहणं, तथा च गृहीत्वा यमलोकपर्यन्तं नयनं, तत् यमस्य कार्यम्। अर्थात् यमः स्वस्वकर्तव्यं कुरुते। कुतः? अस्य ब्रह्मणः भयेनैव इत्यर्थः। अनन्तरं किमर्थम् एवम् उक्तम् इति चेत् तत्र उच्यते वातादयो हि महारहाः स्वयमीश्वराः सन्तः पवनादिकार्येषु आयासबहुलेषु नियताः प्रवर्तन्ते। वातादयः नाम वायु इत्यादि देवताः अत्र उच्यन्ते। तर्हि वायुवादिदेवताः महारहाः, महारहाः नाम अत्यन्तं पूज्यतमाः ते। तथा च अर्हणार्हाः इत्यर्थः। महारहाः नाम पूजार्हाः, पूज्यतमाः। स्वयमीश्वराः सन्तः ताः देवताः स्वयं तेषाम् ईश्वरत्वं वर्तते, नियन्तृत्वं वर्तते। तथापि पवनादिकार्येषु आयासबहुलेषु अत्यन्तं पूर्वकं क्रियमाणेषु कर्मसु ते पवनादिकार्येषु नाम वायोः कार्यं पवनं। पवनं नाम पवते इति पवनं। पवते नाम वाति इत्यर्थः। तर्हि तत्तत् कार्येषु, पवनादिकार्येषु आयासबहुलेषु अत्यन्तं प्रयत्नेन क्रियमाणेषु एतेषु अपि नियताः प्रवर्तन्ते। नियताः प्रवर्तन्ते नाम नियमेन तेषां प्रवृत्तिर्वर्तते। कदापि तस्मात् कार्यात् व्यभिचारो नास्ति। सर्वदा ते स्वस्वकार्यं कुर्वन्तः एव भवन्ति वातादयः। तथा च वायुवादयः देवताः कस्मात् भयात् एवं कुर्वन्ति? यतः यदि कस्यचन नियन्तुः भयं नास्ति, कश्चन नियन्ता न स्यात्, तदानीं नियततया सर्वेषामपि अव्यभिचरिततया कार्याणि न सम्पद्येरन्। अतः कश्चन नियन्ता अपेक्षितः। तेन ज्ञायते वातादयः देवताः नियततया कार्यं कुर्वन्ति इत्युक्ते तेषां नियन्त्रकः कश्चन वर्तते, ईश्वरः अस्ति, तदेव ब्रह्म। तथा च तस्य ब्रह्मणः भयादेव नाम येन ते नियुक्ताः भवन्ति तस्य भयेनैव ते सर्वदा कार्याणि कुर्वन्तः भवन्ति इत्यर्थः। तथा च पवनादिकार्येषु आयासबहुलेषु नियताः प्रवर्तन्ते। तद्युक्तं प्रशास्तरि सति अन्यस्मिन् प्रशास्तरि सति नियमेन तेषां प्रवर्तनम्। अर्थात् एताः सर्वापि देवताः ईश्वरत्वं तेषां वर्तते, नियन्तृत्वं वर्तते इति कृत्वा ते सर्वेपि ते सर्वेपि वातादयः देवाः बलवन्तः। तर्हि तेषां मध्ये एव कलहः कदाचित् भवितुमर्हति, किन्तु नियततया तेषां कार्यं दृश्यते इत्यतः कलहादिकं विना ते कार्यं कुर्वन्ति इत्युक्ते कोऽर्थः? यद्यपि तत्र दिक्पालाः नैके ऐश्वर्यादिमन्तः बहवः वर्तन्ते,
तथापि विरुद्धकार्याणि न दृश्यन्ते नियततया कार्याणि कुर्वन्ति इत्युक्ते प्रशास्तरि सति अन्यस्मिन् प्रशास्तरि सति एतेभ्यः भिन्नः कश्चन प्रशास्ता ईश्वरः यः नियन्ता अस्ति चेदेव तेषां प्रवर्तनं भवितुमर्हति तेषाम् अविवादेन प्रवर्तनं स्वस्वकार्येषु भवितुमर्हति इत्यतः तस्मात् अस्ति भयकारणं तेषां प्रशास्त्रब्रह्म तेन किं ज्ञायते कश्चन किञ्चित् प्रशास्तृ वर्तते तदेव ब्रह्म अतः प्रशास्त्रब्रह्म अस्ति इति नाम एतेषां सर्वेषामपि प्रवृत्त्या एव नियतप्रवृत्त्या एव ज्ञायते तथा च वातादयः देवाः नियततया स्वस्वकार्येषु प्रवर्तन्ते इत्युक्ते तेषां प्रवर्तकः कश्चन नियन्ता प्रशास्ता ईश्वरः ब्रह्म वर्तते इति ज्ञायते इत्यर्थः तस्मात् अस्ति भयकारणं तेषां प्रशास्त्रब्रह्म यतः ते भृत्याः इव राज्ञः अस्माद् ब्रह्मणः भयेन प्रवर्तन्ते तत्र हेतुमेव तत्र विशेषेण वदन्ति विस्तरेण यतः ते भृत्याः इव नाम तेषां प्रवृत्तिः कथं दृष्टा यथा राज्ञः कश्चन भृत्यः अस्ति स च भृत्यसेवकः स च सेवकः यथा राजा आदिशति तम् आदेशं सर्वथा अनुपालयन्ति कुतः तः राज्ञः तत्र दण्डादिभयेनैव राजा दण्डधारी अस्ति तथा च कदाचित् सः दण्डयति अस्मान् यदि कर्तव्यच्युतो भवामः कर्तव्यच्युताः भवेम तर्हि अवश्यमेव राज्ञः दण्डस्य पात्राणि भवेम इति कृत्वा ते भीताः सन्तः सर्वदा स्वस्वकार्येषु यथा रताः भवन्ति तद्वत् वायुवादयः अपि यस्य परमेश्वरस्य भयेनैव नियततया ते स्वस्वकार्येषु प्रवर्तन्ते इति ज्ञायते अतः यतः ते भृत्याः इव राज्ञः अस्माद् ब्रह्मणः भयेन प्रवर्तन्ते तच्च भयकारणम् आनन्दं ब्रह्म अत्र भयकारणं किम् इति चेत् ब्रह्म तच्च ब्रह्म किं रूपम् यद्यपि भयकारणं किन्तु तत् आनन्दरूपम् तथा च भयकारणम् आनन्दरूपं ब्रह्म आनन्दं ब्रह्म भयकारणमस्ति नाम तत्र पूर्वमपि आनन्दस्वरूपत्वं यत् प्रतिपादितं ब्रह्मणः तदेव ब्रह्म वस्तुतः प्रशास्तृ वर्तते इत्यर्थः यदेष आकाश आनन्दो न स्यात् इत्यत्रापि आनन्दस्य प्रतिपादनं कृतमस्ति तदेव ब्रह्म प्रशास्तृ वर्तते इत्यर्थः तस्यास्य ब्रह्मणः आनन्दस्य एषा मीमांसा विचारणा भवति तथा च तस्यास्य ब्रह्मण एतादृशस्य प्रशास्तुः ब्रह्मणः आनन्दस्य नाम ब्रह्मरूप आनन्दः यः वर्तते तस्य एषा मीमांसा भवति मीमांसा नाम विचारः इत्यर्थः मीमांसा विचारः मीमांस्यते विचार्यते इत्यर्थः अनन्तरं पूजितविचारः इत्यर्थः माने इति धातु अथवा मानपूजायाम् इति धातु तथा च तेन मीमांसा इत्युक्ते विचारः इत्यर्थः विचारः क्रियते कस्य विचारः क्रियते आनन्दस्य विचारः क्रियते कस्य आनन्दस्य यः प्रशास्ता वर्तते तस्य तथा च प्रशास्तुः ब्रह्मणः आनन्दस्य एषा विचारणा भवति तदेव उक्तं सैषानन्दस्य मीमांसा भवति इत्यनेन किम् आनन्दस्य मीमांस्यम् इत्युच्यते किम् आनन्दस्य मीमांस्यं किम् अर्थात् आनन्दः नाम आनन्दस्वरूपस्य यथा दुःखादीनां परिचयो वर्तते लोके तद्वद् आनन्दस्यापि परिचयः अस्ति खलु तर्हि ज्ञातस्यैव विचारः कुतः अज्ञाते विषये खलु विचारः भवति आनन्दो नाम सर्वेषाम् अनुभवविषयः तर्हि तस्य आनन्दस्य किं विचार्यते आनन्दः कीदृशः इति सर्वे जानन्ति तर्हि तस्य विषये विचारः न भवत्येव एवं सति किं विचार्यते इति चेत् तदानीं तदेव प्रश्नः किम् आनन्दस्य मीमांस्यम् आनन्दस्य किं विचार्यते किं मीमांस्यमस्ति विचार्यं किं वर्तते तदानीमुच्यते किम् आनन्दो विषयविषयीसम्बन्धजनितः लौकिकानन्दवत् आहोस्वित् स्वाभाविकः
इत्येवम् एषा आनन्दस्य मीमांसा। तर्हि आनन्दविषये किं विचार्यते, विचार्यविषयः कः इति चेत् अयमेव विचारविषयः। कः? किम् आनन्दः, अर्थात् अयं यः आनन्दः सः विषयविषयीसम्बन्धजनितः लौकिकः, लौकिकानन्दवत्, अर्थात् यथा लौकिकानन्दः विषयविषयीसम्बन्धजनितः। विषयविषयीसम्बन्धितः वैषयिकानन्दः सर्वोऽपि एवमेव। इदानीं भोजनानन्दः, भोजनेन या तृप्तिः प्राप्यते सा तृप्तिरपि आनन्द एव। तथा च भोजनेन प्राप्यमाणः यः आनन्दः भोजनरूपविषय एवमेव यः भोजनकर्ता वर्तते तस्य च सम्बन्धेन जायमानः। तथा च विषयविषयीसम्बन्धेन जायमानः सर्वोऽपि लौकिकः आनन्दः। तद्वदेव अर्थात् विषयविषयीसम्बन्धजनितः, नाम तत्र जन्यत्वं वर्तते, विषयविषयीभावोऽपि वर्तते। तर्हि एवं रूपेण विषयविषयिणोः सम्बन्धेन जायमानः कश्चन यथा लौकिकः आनन्दः तद्वदेव ब्रह्मानन्दोऽपि वा आहोस्वित् अथवा स्वाभाविकः। स्वाभाविकः नाम अजन्यः, स्वरूपभूतः, कयोश्चित् संयोगेन वा सम्बन्धेन वा जायमानः अयं न इति विकल्पः। अतः स्वरूपानन्दो वा अथवा स्वाभाविक आनन्दो वा इति आनन्दस्य विचारः क्रियते। तथा च आनन्दरूपविषये लौकिकानन्दवत् विषयविषयीजन्यः जन्यत्वं वर्तते वा अथवा स्वाभाविकत्वं वर्तते वा इति विचारः क्रियते, आनन्दस्य मीमांसा क्रियते। तथा च नित्यो वा अनित्यो वा इति तत्र आनन्दः विचार्यते इत्यर्थः। अनन्तरम् अत्र विषयः कः, विषयी च कः इति चेत् यथा भोजनादिकं विषयः, अनन्तरं तत्र यः अनुभविता वर्तते पुरुषः जीवः सः विषयी वर्तते। इत्थं विषयविषयिणोः तत्र सम्बन्धेन आनन्दः कश्चन जायते, सः वैषयिकः आनन्दः इत्युच्यते। तादृशवैषयिक आनन्दसमः अस्ति वा अयं ब्रह्मानन्दः अथवा स्वाभाविको वा? किम् आनन्दः विषयविषयसम्बन्धजनितः लौकिकानन्दवत् आहोस्वित् स्वाभाविकः इत्येवम् एषा आनन्दस्य मीमांसा। तत्र लौकिकः आनन्दः बाह्य आध्यात्मिक साधन संपत्ति निमित्तः उत्कृष्टः, स एषः निर्दिश्यते ब्रह्मानन्दानुगमार्थम्। तत्र लौकिकः आनन्दः नाम यदि ब्रह्मानन्दः अत्र विचारविषयः तर्हि किमर्थम् अत्र युवास्य तत्र यथ एको मानुष आनन्दः तेयेषतं मानुषा आनन्दाः इत्यादि मनुष्यस्य यः आनन्दः, लौकिकः यः आनन्दः सोऽपि अत्र विचार्यते कुतः इति प्रश्नः तदानीम् उच्यते। तत्र लौकिकः आनन्दः अर्थात् मनुष्याणां ये आनन्दाः तत्र लौकिकः आनन्दः बाह्य आध्यात्मिक साधन संपत्ति निमित्तः उत्कृष्टः। नाम लौकिकानन्दः कथम् इदानीं लोके उत्कृष्टः इति चेत् बाह्य आध्यात्मिक साधन संपत्ति निमित्तः, बाह्य उपायाः ये वर्तन्ते, बाह्य साधनानि यानि वर्तन्ते तेषां साधनानाम् एवमेव तत्र आध्यात्मिकसाधनम्, आध्यात्मिकसाधनानि नाम तत्र देहमधिकृत्य, आध्यात्मिकं नाम अत्र देहमधिकृत्य वर्तमानानि यौवनादीनि यानि वर्तन्ते तान्येव अत्र आध्यात्मिकानि इत्युच्यन्ते। तेषां द्विविधानां साधनानां सम्पत्तिः, सम्पत्तिर्नाम मेलनं, सम्बन्धः। तथा च बाह्य आध्यात्मिक साधन संपत्ति नाम द्विविध साधनमत्र उक्तम्। बाह्यं नाम विषयाः ये वर्तन्ते, बाह्यविषयाः, अनन्तरं देहादयः, देहादि अवस्थाः वा, यौवनादि अवस्थाः वा। तथा च बाह्य आध्यात्मिकरूप साधनद्वयसम्पत्ति निमित्तः, सम्पत्तिर्नाम अत्र मेलनमित्यर्थः, तादृशसम्बन्धनिमित्तः उत्कृष्टः दृष्टः लोके। लौकिकः आनन्दः एवं रूपः भवति। स एषः निर्दिश्यते ब्रह्मानन्दानुगमार्थम्। अर्थात् लौकिकः यः आनन्दः सः कुत्रचित् काष्ठात्वं प्राप्नोति, अत्यन्त नाम निरतिशय स्वरूपत्वं प्राप्नोति इत्यर्थः। कुत्रचित् तस्य अन्तः भवति, अतः क्वचित् काष्ठां स्थितिं प्राप्नोति।
तथा च सातिशयः सः आनन्दः, लौकिकः आनन्दः सर्वोऽपि सातिशयः इति कृत्वा तस्य आनन्दस्य मूलम् अथवा निरतिशयस्वरूपं किम् इति विचारणीयमस्ति। अतः ब्रह्मानन्दानुगमार्थम् अर्थात् ब्रह्मानन्दः यः वर्तते स च आनन्दः लौकिकानां सर्वेषामपि आनन्दानां काष्ठारूपः वर्तते इति कृत्वा स च आनन्दः विचारणीयः अस्ति इत्यतः इतः आरभ्य सर्वविध आनन्दाः अत्र विचार्यन्ते ब्रह्मानन्दस्य उत्कृष्टत्वसम्पादनाय अथवा उत्कृष्टत्वज्ञानाय। अनेन हि प्रसिद्धेन आनन्देन व्यावृत्तविषयबुद्धिगम्यः आनन्दः अनुगन्तुं शक्यते। पूर्वं विषयविषयसम्बन्धजनितः लौकिकानन्दः इत्युक्तम्। इदानीं ब्रह्मानन्दस्य किं रूपत्वं, कथं ब्रह्मसाक्षात्कारः केन साक्षात्क्रियते इत्यादिकमुच्यते। प्रसिद्धेन आनन्देन अर्थात् यः लौकिकः आनन्दः प्रसिद्धः तेन व्यावृत्तविषयबुद्धिगम्यः, व्यावृत्तविषयबुद्धिगम्यः अर्थात् तत्र विषयविमुखः यः वर्तते तादृशविषयानुसन्धानविमुखः यः विद्वान् ब्रह्मज्ञानी तस्य बुद्धिगम्यः अयम् आनन्दः। सः निवृत्तः अस्ति। कस्मात् निवृत्तः? व्यावृत्तः कस्मात्? विषयेभ्यः व्यावृत्तः। तादृशव्यावृत्तः यः ज्ञानी तस्य बुद्धिगम्यः वर्तते। नाम केवलब्रह्मज्ञानिना एव अनुभूयमानत्वं ब्रह्मानन्दे वर्तते। नाम शुद्धब्रह्मानन्दस्य कृत्स्नतया अनुभवः केवलं ब्रह्मज्ञानिनः भवति। अतः लौकिकानन्दस्य तु सर्वैर्जीवैः क्रियते किन्तु परिच्छिन्नतया क्रियते। अतः अपरिच्छिन्नः यः ब्रह्मरूपः आनन्दः सः केवलं ब्रह्मज्ञानिनां बुद्धिगम्यः इत्यतः व्यावृत्तविषयबुद्धिगम्यः आनन्दः अनुगन्तुं शक्यते। लौकिकानन्दद्वारा एतादृशः निरतिशयः ब्रह्मानन्दः ज्ञातुं शक्यः इति कृत्वा लौकिकानन्दात् अलौकिकब्रह्मानन्दपर्यन्तं विचारः क्रियते। लौकिकोऽपि आनन्दः ब्रह्मानन्दस्यैव मात्रा, मात्रा नाम अत्र अवयवः इत्यर्थः। लौकिकोऽपि आनन्दः, तर्हि लौकिकानन्दः ब्रह्मानन्दः इति अत्यन्तं परस्परं भिन्नौ वा इति चेत् न भिन्नौ। ब्रह्मानन्द एव वस्तुतः लौकिकानन्दोऽपि, किन्तु लौकिकः आनन्दः इत्युक्ते तत्तदुपाधिद्वारा प्रकाश्यमानः इत्यतः औपाधिकः आनन्दः सः भवति। अत एव वैषयिकः आनन्दः इत्युच्यते। तादृशः लौकिकोऽपि आनन्दः ब्रह्मानन्दात् न भिन्नः। अतः लौकिकोऽपि आनन्दः ब्रह्मानन्दस्यैव मात्रा, यः ब्रह्मानन्दः तस्यैव अवयवविशेषः। अविद्यया तिरस्क्रियमाणः यदा सः आनन्दः अविद्यया तिरस्क्रियते। अविद्यया तिरस्क्रियते इत्यस्य कः आशयः? नाम विवेकः यदा भवति तदानीं तत्र विवेकनिमित्तात् तारतम्यम् अनुभूयते। यस्य विवेकः तस्य अतिशयितः आनन्दः, यस्य अविवेकः तस्य न्यूनः आनन्दः। अत एव अहं दुःखी इति अनुभवः सर्वदा अस्माकं भवति। कुतः? अविद्याकारणात्, अविवेकवशादेव। तथा च चेतनाचेतनयोः अविवेकवशात् अस्माकम् आनन्दस्य स्फुरणं न भवति। अतः अविद्यया तिरस्क्रियमाणे यदा अयम् आनन्दः अविद्यया तिरस्क्रियते तदानीं विज्ञाने उत्कृष्यमाणायाञ्च अविद्यायां तत्र अविद्यया तिरस्क्रियमाणे विज्ञाने इत्यर्थः। यदा विज्ञानं नाम विवेकः अविद्यया यदा तिरस्क्रियते तत्प्रयोजकः इत्यर्थः। नाम किमर्थं लौकिकः आनन्दः निकृष्टः इत्युच्यते। किमर्थं निकृष्टः इति चेत् अयम् आनन्दः, लौकिकः आनन्दः अविद्यया यदा विवेकः तिरस्क्रियते तदानीम् अनुभूयमानः आनन्दः। अतः एवमेव इतोपि एकं तत्र प्रयोजकम् उच्यते। तत्र विवेकाभिभवः एकः प्रयोजकः निकर्षप्रयोजकः जातः। इतोपि निकर्षप्रयोजकाः चत्वारः उच्यन्ते। उत्कृष्यमाणायाञ्च अविद्यायां ब्रह्मादिभिः कर्मवशात्, नाम यदा अविद्या उत्कृष्टा भवति, नाम अविद्या वर्धते तदानीमपि लौकिकानन्दः नाम अत्यन्तं निकर्षः आनन्दः अनुभूयते। अतः उत्कृष्यमाणायाञ्च एतदपि अविद्यायाः उत्कर्षोऽपि तत्र लौकिकानन्दस्य निकर्षे प्रयोजकः। उत्कृष्यमाणायाञ्च अविद्यायां
ब्रह्मादिभिः कर्मवशात् यथा विज्ञानं विषयादिसाधनसम्बन्धवशाच्च अर्थात् कर्मवशात् इति कर्म अपि एकं प्रयोजकं भवति तथा च कर्मवशात् इत्युक्ते कर्म अपकर्षतारतम्येन यस्य यादृशं कर्म कपूयचरणाः रमणीयचरणाः इत्यादिभिः पुण्यजनाः एवमेव पापवन्तः एते सर्वेपि प्रदर्श्यन्ते तर्हि यदि अत्यन्तं पापं कर्म वर्तते चेत् तस्य आनन्दानुभवः न्यूनः भवति अतः कर्मवशात् इत्युक्तं तदपि कर्मापि एकं प्रयोजकं भवति आनन्दानुभवे एवमेव यथा विज्ञानं विभाव्यमानः तत्तत् नाम कर्मवशात् यथा विज्ञानं विभाव्यमानः अथवा अनुभूयमानः सः आनन्दः विषयादिसाधनसम्बन्धवशाच्च अर्थात् इतोपि प्रयोजकमुच्यते विषय अपकर्षादिकमपि तत्र प्रयोजकम् इत्यर्थः विषयादिसाधनसम्बन्धवश यादृशः विषयः इत्युक्ते विषयस्य आधारेणापि आनन्दस्य प्रकर्षः अथवा अपकर्षः निर्धार्यते तथा च तत्तद्विषयानुगुण्येन तत्तज्जीवस्य कर्मानुगुण्येन तत्तज्जीवस्य अविद्यानुगुण्येन तज्जनित अविवेक अनुसारञ्च इत्येवं रूपेण प्रयोजकचतुष्टयं स्वीकृत्य लौकिकानन्दः निकर्षः आनन्दः निकृष्टः आनन्दः इति लौकिकानन्दस्य निकर्षत्वं प्रतिपादितम् इत्थम् एतादृशः आनन्दः लौकिकानन्दः एवं रूपेण निमित्तचतुष्टयेन प्रयोजकचतुष्टयेन उत्पद्यते इत्यतः स च विषयादिसाधनसम्बन्धवशाच्च विभाव्यमानश्च लोके अनवस्थितः नाम अनेकरूपः इत्यर्थः सर्वे अपि आनन्दाः अत्र समानाः न सन्ति निद्रया अनुभूयमानः आनन्दः भिन्नः भोजनेन प्राप्यमानः आनन्दः भिन्नः एवं रूपेण तत्तद्विषयानुभवेन जायमानः अनुभवः कश्चन भिन्नः अस्ति इति कृत्वा स च अनवस्थितः लौकिकः सम्पद्यते एकैव आनन्दः ब्रह्मानन्दः तत्तदुपाधि संयोगेन अथवा एवं रूपेण यथा अविद्या अनन्तरम् अविवेकः अनन्तरं कर्म अनन्तरं विषयादि साधनसम्बन्धः इत्येवं प्रयोजकचतुष्टयकारणेन एक एव ब्रह्मानन्दः लौकिकत्वं प्राप्य तत्र अनेक विधतां प्राप्नोति एक एव आनन्दः अनेकविधतां प्राप्नोति इत्यर्थः तथा च अनवस्थितो नाम अनेकरूपः इत्यर्थः अथवा अपकर्षतारतम्योपेतः इत्यर्थः अपकर्षतारतम्यं नाम एकस्य अपेक्षया एकम् अपकृष्टं भवति इत्थं लौकिकः सम्पद्यते स एव अविद्या कामकर्म अपकर्षेण अयमेव आनन्दः इत्युक्ते यथा यथा अविद्यादिकम् अविवेकादिकं पूर्वोक्त प्रयोजकचतुष्टयमपि वर्धते तथा तथा आनन्दस्य अनुभवः न्यूनो भवति अविद्या वर्धते चेत् अविवेकः वर्धते चेत् कर्म वर्धते चेत् एवमेव विषयादिसाधनसम्बन्धोऽपि यदि तादृशः भवति चेत् तस्य आनन्दस्य प्रकर्षः न्यूनः भवति तदेव आनन्दः उत्कृष्टोऽपि भवति कदा भवति स एव आनन्दः तदुच्यते स एव अविद्याकर्म अपकर्षेण एतेषां चतुर्णामपि तत्र नाशनेन अवसाधनेन यथा यथा तेषां प्रमाणानां न्यूनता भवति तथा तथा आनन्दस्य उत्कर्षः अपि अधिको भवति तदेव उच्यते अविद्या काम कर्म अपकर्षेण अविद्यायाः कामस्य इच्छायाः एवमेव कर्मणः च अपकर्षः यथा भवति तथा तथा आनन्दस्य उत्कर्षः भवति मनुष्यगन्धर्वादि उत्तरोत्तरभूमिषु नाम अग्रे नानाविधभूमयः पदानि अवस्थाः उच्यन्ते तासु अवस्थासु अनुभूयमानन्दस्य आनन्दस्य उत्कर्षः प्राप्यते यथा यथा अविद्या काम कर्म एतेषां त्रयाणां तत्र न्यूनता स्यात् यथा यथा अपकर्षः अविद्या कामकर्मणां तथा तथा आनन्दस्य अनुभूयमानस्य आनन्दस्य उत्कर्षः जायते मनुष्यगन्धर्वादि उत्तरोत्तरभूमि तत्र मनुष्यगन्धर्वः देवगन्धर्वः पितरः आजानजपितरः एवमेव कर्मदेवाः इत्यादि नानाविधस्तराः तत्र प्रतिपाद्यन्ते तत्र सर्वत्रापि आनन्दस्य उत्कर्षः अनुभूयते एकस्य अपेक्षया अपरस्य शतगुणकः आनन्दस्य प्रकर्षः अनुभूयते कुतः इति चेत् उत्तरोत्तरभूमिषु अविद्याकामकर्मणां शिथिलता प्राप्ता अस्ति इत्यतः तथा च स एव
आनन्दः अविद्या कामकर्म अपकर्षेण मनुष्यगन्धर्वादि उत्तरोत्तरभूमिषु अकामहत विद्वत् श्रोत्रिय प्रत्यक्षो विभाव्यते अर्थात अग्रे सर्वत्रापि या या भूमिरुच्यते मनुष्यगन्धर्वः देवगन्धर्वः इत्यादि भूमयः तेषु तासु सर्वास्वपि अकामहत विद्वच्छ्रोत्रिय प्रत्यक्षः तत्र एकं विशेषणम् उच्यते अकामहतः सः स्यात् श्रोत्रियः सः स्यात् विद्वान् च सः स्यात् इति विशेषणत्रयम् उच्यते तस्य विवरणम् अग्रे अस्ति तथा च अकामहतत्वं नाम इच्छया अनिष्पीडितत्वं तस्य स्यात् अनन्तरं विद्वान् सः स्यात् श्रोत्रेश्च सः स्यात् एतादृशस्य प्रत्यक्षेण अनुभवः भवति ते ते आनन्दा तत्तद्भूमिषु ते ते आनन्दाः उत्कृष्टतया प्रत्यक्षीक्रियन्ते शतगुणोत्तर उत्कर्षेण कथं विभाव्यते शतगुण उत्कर्षेण नाम पूर्वपूर्वभूम्यपेक्षया शतगुण इण्टु नाम ईस् टु 100 तावत् अनुभूयते इत्यर्थः अग्रिमभूमिषु तथा च शतगुणोत्तरोत्कर्षेण यावद्धिरण्यगर्भस्य ब्रह्मणः आनन्दः इति हिरण्यगर्भस्य ब्रह्मणः आनन्दः यः वर्तते तावत्पर्यन्तमपि एवं रीत्या सातिशयत्वम् अस्ति एकस्य अपेक्षया एकस्य उत्कृष्टत्वं शतगुण उत्तर उत्कृष्टत्वम् इत्यर्थः तादृश तारतम्यभावः सर्वेषु आनन्देषु वर्तते तावत्पर्यन्तम् उत्कृष्टस्य तारतम्यम् अनुभूयते निरस्ते तु अविद्याकृते विषयविषयी विभागे विद्यया स्वाभाविकः परिपूर्णः एकः आनन्दः अद्वैतः भवति इत्येतमर्थं विभावयिष्यन्नाह युवा प्रथमवयाः इति तत्र युवा स्यात् साधु युवाध्यायकः आशिष्ठो दृढिष्ठो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः ते ये शतं मानुषा आनन्दाः इति मन्त्रः विशेषणानि उच्यन्ते युवा स्यात् साधु युवाध्यायकः किमर्थमेतदुच्यते इति प्रथमम् उच्यते तत्र उत्तरोत्तरम् आनन्द उत्कर्षे पूर्वोक्तानाम् आनन्दानाम् अपकर्षः ज्ञायते तथा च उत्तरोत्तरभूमिषु अकामहतत्वम् एवमेव विद्वत्त्वं श्रोत्रियत्वम् इति यद्विशेषणं तादृशविशेषविशिष्टस्य शतगुणक उत्कृष्ट आनन्दः अनुभूयते इत्युक्तम् निरस्ते तु अविद्याकृते विषयविषयी विभागे अर्थात् एवं रूपेण सर्वेपि हिरण्यगर्भानन्दपर्यन्तमपि हिरण्यगर्भस्य ब्रह्मणः यः आनन्दः तावत्पर्यन्तमपि अनुभूयमानाः सर्वेपि आनन्दाः तरतमभावविशिष्टाः कुतः यतः विषयविषयी संयोगेन जायमानाः ते निरस्ते तु अविद्याकृते विषयविषयीसम्बन्धः विषयविषयीसम्बन्धजनितः आनन्दः लौकिकानन्द इत्युक्तं हिरण्यगर्भ आनन्दपर्यन्तमपि तदागतम् अनन्तरं ततः परं किं भवति शुद्धः आनन्दः तदेव स एको ब्रह्मण आनन्दः इति अन्ते उच्यते तर्हि हिरण्यगर्भब्रह्मणः आनन्दपर्यन्तं ये आनन्दाः जायन्ते ते सर्वेपि विषयविषयीसम्बन्धेन जायमानाः विषयविषयीसम्बन्धश्च अविद्याजन्यः तथा च यदा विषयविषयी विभागः अविद्याजन्यः यः विभागः नश्यति कदा नश्यति यदा अविद्या नश्यति तथा च निरस्ते तु अविद्याकृते विषयविषयविभागे विषयविषयविभागः अविद्याजन्यः तादृश अविद्याकृतः विषयविषयविभागः यदा निरस्तो भवति नाम यदा अविद्यायाः नाशो भवति इत्यर्थः केन विद्यया ज्ञानेन तथा च विद्यायाः विरोधी विद्या एव तथा च विद्यया यदा विद्यायाः नाशो भवति स्वाभाविकः परिपूर्णः एकः आनन्दः अद्वैतः भवति इत्येतमर्थं विभावयिष्यन् तथा च तदानीं स्वाभाविकः सर्वेषाम् आनन्दानां मूलभूतः यः आनन्दः सः स्वाभाविकः ब्रह्मणः यः स्वाभाविकः आनन्दः परिपूर्णः अपरिच्छिन्नः इत्यर्थः निरतिशयः अपरिच्छिन्नः निरुपाधिकः परिपूर्णः एकः आनन्दः तत्र अनेकत्वं नास्ति कुतः यतः उपाधिजन्यत्वं नास्ति अनेकत्वम् उपाधिजन्यं तन्नास्ति औपाधिकः आनन्दः सः नास्ति इति कृत्वा तादृशः यः एकः परिपूर्णः आनन्दः अद्वैतः अद्वैतो भवति तदानीं सः आनन्दः अद्वैतो भवति एकमेवाद्वितीयो भवति
इत्येतमर्थं विभावयिष्यन् अमुमर्थं वक्तुमेव अग्रे आरम्भः कृतः युवा स्यात् साधु युवाध्यायकः इति। इत्युक्ते इदानीं कम्पेरिसन् क्रियते। मनुष्यस्य यः उत्कृष्टः आनन्दः, मनुष्यलोके प्राप्यमाणः यः उत्कृष्टः आनन्दः, तेन सह उत्तरोत्तरभूमिषु अनुभूयमानः शतगुणः उत्कृष्टः आनन्दः यः वर्तते तस्य आनन्दः, अनन्तरं ब्रह्मानन्दपर्यन्तमपि एवं रूपेण तत्र तुलना क्रियते। तस्य आरम्भः इदानीम् आरब्धः। प्रथमः उत्कृष्टानन्दः कः? लौकिकानन्दः। स च लौकिकानन्दः किं रूपः भवति इति चेत्, कस्य भवति उत्कृष्टानन्दः इति चेत्, युवा स्यात् साधु युवाध्यायकः, आशिष्टो दृढिष्टो बलिष्ठः, तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात्, स एको मानुष आनन्दः। तर्हि मानुषानन्देषु उत्कृष्टानन्दः किं रूपः, कस्य भवति इति इदानीम् उच्यमानमस्ति। युवा स्यात्, युवा नाम कोऽर्थः? युवा नाम प्रथमवयाः इत्यर्थः। यौवने विद्यमानः यः, तस्य सः यौवने आनन्दस्य उत्कृष्टता अनुभूयते, अतः युवा स्यात्। युवा स्यात् किन्तु कदाचित् सः असाधुः भवति चेत् तस्य आनन्दः उत्कृष्टः न भवति, अतः साधुरपि स्यात् सः। साधुः नाम साधुः युवा इति। युवा स्यात् साधु युवाध्यायकः। तथा च सः पूर्ववया अपि स्यात्, एवमेव यथोक्तकारी स्यात् इत्यर्थः। यथोक्तकारी, साधु नाम यथोक्तकारी, गुरुणा आदिश्यते यथा, शास्त्रेण आदिश्यते यथा, तत् करोति, विधेयः इत्यर्थः। साधु युवा स्यात्। साधुश्च असौ युवा चेति, कर्मधारय, साधुश्च असौ युवा चेति, साधु युवा। यूनः विशेषणं, यः युवा वर्तते तस्य विशेषणमिदं। कुतः एवमुच्यते? तदुच्यते युवापि असाधुर्भवति। लोके युवानः बहवः वर्तन्ते, किन्तु सर्वेपि साधवः न। अतः अपि च ये साधवः ते सर्वेपि युवानः अपि न। तदेव उक्तं, युवा अपि असाधुर्भवति लोके। युवा भूत्वापि कश्चन असाधुः स्यात्, यथोक्तकारी न स्यात्। साधुर्भूत्वापि कश्चन अवस्थाविशेषेण युवापि न स्यात्, वृद्धः स्यात्। तदुभयमपि निषेद्धमत्र युवा स्यात् साधुयुवा इत्युक्तम्। साधुरपि अयुवा, साधुरपि अयुवा दृष्टः लोके, अतः विशेषणं युवा स्यात् साधुयुवा इति। उभयमपि भवेत्, युवत्वमपि स्यात् साधुत्वमपि स्यात् साधुयुवत्वमपि स्यात् इत्यर्थः। अग्रिमविशेषणं किं भवति? अध्यायकः। नाम युवा स्यात् साधुयुवा स्यात्, अध्यायकः सः स्यात्। अध्यायको नाम अधीतवेदः सः स्यात्, शास्त्रज्ञः सः स्यात्। अग्रे आशिष्टः सः स्यात्, आशुतमः। आशिष्टो नाम आशुतमः। आशुतमः नाम तत्र भोग्येषु वस्तुषु यथाकालम् अविलम्बेन प्रवृत्तिमान् इत्यर्थः। तत्र भोग्येषु वस्तुषु तस्य प्रवृत्तिप्रतिबन्धकं किमपि न स्यात्, अतः सः आशिष्टः स्यात्। दृढिष्टः अपि स्यात्, दृढतमः स्यात् सः। दृढतमः नाम यथा युद्धादिषु तत्र प्रवृत्तौ मनोधैर्यं तस्य स्यात्, तादृशः सः स्यात्, स एव दृढिष्ठः इत्युच्यते। दृढतमः इत्यर्थः। इतोपि चतुर्थं विशेषणं किं? बलिष्ठः अपि स्यात्। बलिष्ठः नाम बलवत्तमः, तस्य कायिक नाम पुष्टिः स्यात्, अथवा बलातिशयविशेषः तस्य स्यात्। तथा च बलिष्ठः बलवत्तमः इत्युक्ते साधुयुवा, अध्यायकः, आशिष्टः, बलिष्ठः, दृढिष्ठः, बलिष्ठः इत्येतादृशविशेषणविशिष्टः कश्चन एवम् आध्यात्मिकसाधनसम्पन्नः। आध्यात्मिकसाधनसम्पन्नो नाम तत्र देहे यानि अनुकूलानि भवन्ति, आनुकूल्यं यद् भवति तत्सर्वं स्यात् इत्यर्थः। नाम देहमधिकृत्य यानि साधनानि भवन्ति तानि सर्वाण्यपि साधनानि तस्य स्यात्। अत्र आध्यात्मिकं नाम आत्मशब्देन अत्र देहः उक्तः। देहे यावन्ति साधनानि भवन्ति, इन्द्रियाणि स्युः, अवयवाः स्युः, ते सर्वेपि अथवा तानि सर्वाण्यपि सक्षमानि भवेयुः, समर्थानि भवेयुः। तथा च बाह्यसाधनसम्पन्नः एवमेव शारीरिकसाधनसम्पन्नः सः स्यात्। एवम् आध्यात्मिकसाधनसम्पन्नः
तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् इत्येवं रूपेण बाह्य आन्तरकसाधनसम्पन्नः यः तस्य इदमपि स्यात् किं स्यात् तस्य पुरुषस्य इयं पृथिवी पृथिवी नाम उर्वी भूमिः सर्वा वित्तस्य पूर्णा स्यात् नाम सः राजा स्यादित्यर्थः सः राजापि स्यात् एवं विशेषणविशिष्टः अपि स्यात् राजापि स्यात् कीदृशः तस्ययं पृथिवी उर्वी सर्वा वित्तस्य वित्तेन उपभोगसाधनेन दृष्टार्थेन अदृष्टार्थेन च कर्मसाधनेन सम्पन्ना पूर्णा स्यात् अर्थात् तस्य राज्ये यत्किञ्चित् अपेक्षते तत् सर्वं स्यात् नाम सर्वावित्तस्य पूर्णा स्यात् वित्तं नाम अत्र सर्वविध तत्र साधनमित्यर्थः सुखसाधनं वित्तेन उपभोगसाधनेन नाम ऐहिक उपभोगसाधनमपि स्यात् आमुष्मिक उपभोगसाधनं नाम कोऽर्थः कर्मसाधनमित्यर्थः तथा च दृष्टार्थेन अदृष्टार्थेन च कर्मसाधनेन नाम दृष्टार्थाः अपि स्युः अदृष्टार्थसाधनानि अपि स्युः तदेव कर्मसाधनमित्यर्थः यज्ञादि साधनानि यानि भवन्ति तानि सर्वाण्यपि तत्र तस्य राज्ये भवेयुः तथा च कर्मसाधनेन सम्पन्ना स्यात् तस्य पृथिवी पूर्णा स्यात् इत्युक्ते राजा पृथिवीपतिरित्यर्थः सः राजा एतैः सर्वैरपि साधनैः विशिष्टः स्यात् स च तस्य यः आनन्दः स एको मानुष आनन्दः तादृशस्य यः आशिष्टः दृढिष्टः बलिष्टः यस्य पृथिवी सर्वा वित्तेन पूर्णा वर्तते तादृशः कश्चन राजा यदि वर्तते तर्हि तस्य यः आनन्दः भवति स च आनन्दः सः शास्त्रज्ञोऽपि स्यात् इत्युक्तं साधु स्यात् युवात् स्यात् साधुयुवाध्यायिकः आशिष्टः इत्यादि विशेषणविशिष्टः यः राजा तस्य यः आनन्दः स च आनन्दः एकः मानुषः आनन्दः नाम मनुष्यैः अनुभूयमान आनन्देषु अत्यन्तम् उत्कृष्टः आनन्दः इत्युक्ते एतादृशविशेषणविशिष्टस्य राज्ञः आनन्दः एव प्रकृष्टः लौकिकः आनन्दः भवति तथा च मनुष्याणां प्रकृष्टः एकः आनन्दः मनुष्येषु उत्कृष्टतमः आनन्दः कः इति चेत् एतादृशस्य राज्ञः आनन्दः अग्रे इतः परं शतगुणितोत्तर आनन्दस्य उत्कर्षः प्रतिपाद्यते एतादृशस्य राज्ञः एकः यः आनन्दः सः मनुष्यलोके अनुभूयमान आनन्देषु उत्कृष्टतमः इत्युक्तम् एतादृश राज्ञः यः आनन्दः ईस् टु 100 इत्युक्ते एतत् शतगुणितः यः आनन्दः भवति तत् समः भवति केन सह इति अग्रे उच्यते तथा च स एको मनुष्यगन्धर्वाणाम् आनन्दः तदुक्तं ते ये शतं मानुषा आनन्दा इदानीम् एकस्य मानुषस्य आनन्दस्य विवरणं कृतम् एतादृशस्य यस्य राज्ञस्य आनन्दः सः उत्कृष्टतमः मनुष्यानन्दः तादृशमनुष्यानन्देन साकं शतं मानुषानन्दाः एतादृश एकः मानुषः आनन्दः शतगुणितं यदा भवति तदानीं स एको मनुष्यगन्धर्वाणाम् आनन्दः अर्थात् मनुष्यगन्धर्वाः इति केचन भवन्ति मनुष्याणाम् अपेक्षया किञ्चित् उपरि वर्तमानाः ते गन्धर्वाः ते देवगन्धर्वापि न मनुष्यगन्धर्वाः तत्र गन्धर्वेषु द्वैविध्यं देवगन्धर्वाः मनुष्यगन्धर्वाश्चेति तत्र मनुष्यगन्धर्वाः किञ्चित् ऐश्वर्यादिशक्तिमन्तो वर्तन्ते नाम ते अप्रत्यक्षीभूताः अपि भवन्ति यदा अपेक्षते यत्र अपेक्षते तत्र गन्तुं शक्नुवन्ति इत्येवं रूपेण नानाविधशक्तयः सामर्थ्यं तेषाम् ऐश्वर्यं भवति तर्हि तादृश मनुष्यगन्धर्वाः ये भवन्ति तेषाम् एकः आनन्दः तेषाम् एकेन आनन्देन साकम् एतादृश मनुष्यलोके अनुभूयमान उत्कृष्टानन्दस्य शतगुणित आनन्देन साकं समः भवति एकः मनुष्यगन्धर्वाणाम् आनन्दः इत्युच्यते तथा च स एको मनुष्यगन्धर्वाणाम् आनन्दः अवगतं 100 मानुष उत्कृष्टः आनन्दः इस् इक्वल् टु 1 तत्र मनुष्यगन्धर्वाणाम् आनन्दः इत्येवं रूपेण अग्रे अग्रे तत्र उत्कर्षः अनुभूयते स एको मनुष्यगन्धर्वाणाम् आनन्दः मानुषानन्दात् शतगुणेन उत्कृष्टः मनुष्यगन्धर्वाणाम् आनन्दो भवति तस्य विवरणं मानुषानन्दात् शतगुणेन उत्कृष्टः भवति इत्यर्थः
मनुष्यगन्धर्वाणाम् आनन्दः। मनुष्याः सन्तः कर्मविद्याविशेषात् गन्धर्वत्वं प्राप्ताः मनुष्यगन्धर्वाः। के ते मनुष्यगन्धर्वाः? कथं ते मनुष्यगन्धर्वत्वपदं प्राप्तवन्तः? तदुच्यते। मनुष्याः सन्तः, ते मनुष्याः एव, किन्तु मनुष्याः वर्तमानाः सन्तः कर्मविद्याविशेषात्, कर्मविद्यया ते गन्धर्वत्वं प्राप्ताः। कर्मणा कदाचित् ते गन्धर्वत्वं प्राप्ताः इत्यर्थः, सूक्ष्मत्वं प्राप्ताः इत्यर्थः। अस्मिन् कल्पे मनुष्याः आसन् ते इत्यर्थः। अस्मिन्नेव कल्पे मनुष्याः आसन्, अनन्तरं कर्मविद्यया ते आकाशादि गमनशक्ति संग्रहं कृतवन्तः इत्यर्थः। तादृशशक्तिवन्तः जाताः कर्मविद्यया। तथा च कर्मविद्याविशेषा गन्धर्वत्वं प्राप्ताः ते एव मनुष्यगन्धर्वाः इत्युच्यन्ते। ते हि अन्तर्धानादिशक्तिसम्पन्नाः सूक्ष्मकार्यकरणाः। अस्माकं तु कार्यञ्च करणञ्च तत्र पाञ्चभौतिकं भवति, एवमेव पञ्चीकृतं च भवति। तथा सूक्ष्मं न भवति, स्थूलमेव भवति प्रायः। तेषां तु सर्वविधकार्यकरणानां सौक्ष्म्यम् अस्माकमपेक्षया सूक्ष्ममित्यर्थः। किन्तु केचन तत्र शक्तयः अपि तेषु वर्तन्ते इत्यर्थः। काश्चन शक्तयः, विशिष्टाः शक्तयः अपि तेषु वर्तन्ते। काः शक्तयः? अन्तर्धानादिशक्तिसम्पन्ना। यतः यदा अपेक्षते तदानीं ततः अन्तर्धानं ते प्राप्नुवन्ति। एवमेव आकाशादि गमनरूपसामर्थ्यमपि आवहन्ति ते मनुष्यगन्धर्वाः। ते हि अन्तर्धानादिशक्तिसम्पन्नाः सूक्ष्मकार्यकरणाः। मनुष्यगन्धर्वाणां कार्यञ्च करणञ्च, नाम शरीरम् इन्द्रियाणि च अत्यन्तं सूक्ष्मानि भवन्ति। तस्मात् प्रतिघात अल्पत्वं तेषाम्। प्रतिघात अल्पत्वं नाम तत्र यद्यपि द्वन्द्वानि प्राप्यन्ते चेदपि तेषां प्रतिघाते निवारणे या शक्तिः, या च सृक्चन्दनादीनाम् आनन्दसाधनानां सम्पत्तिः सा च अस्ति। अर्थात् यदि द्वन्द्वादिकं प्राप्यते तदानीं तेषां प्रतिबन्धकादिकं प्राप्यते, तदानीं तत् निवारणं ते झटिति कर्तुं शक्नुवन्ति इत्यर्थः। अतः तस्मात् प्रतिघात अल्पत्वं। प्रतिघात अल्पत्वं नाम तेषां प्रतिघातः यः भवति तस्यैव अल्पत्वं वर्तते। तेषां द्वन्द्वप्रतिघातशक्तिः कुतः? तेषां तथा शक्तिरस्ति, द्वन्द्वप्रतिघातशक्तिरस्ति, तन्निवारणशक्तिरस्ति इत्यतः। साधनसम्पत्तिश्च तथा च तादृशसाधनसम्पत्तिः तेषां वर्तते। ततः अप्रतिहन्यमानस्य प्रतीकारवतः मनुष्यगन्धर्वस्य, ततः अप्रतिहन्यमानस्य नाम तादृशप्रतीघातैः अप्रतिहन्यमानाः एते प्रतीकारवतः मनुष्यगन्धर्वस्य स्यात् चित्तप्रसादः। अर्थात् एवं रूपेण प्रतिबन्धकानां निवारणे सति तेषाम् आनन्दस्य उत्कर्षः अवश्यमेव अनुभूयते। अस्माकं तु आनन्दस्य अनुभवे सन्ति बहवः विघ्नाः। तर्हि तेषां विघ्नानां दूरीकरणाय वयं न समर्थाः इति कृत्वा अस्माभिः अनुभूयमानन्दस्य आनन्दस्य प्रमाणं, तस्य उत्कृष्टत्वमपि अत्यन्तं न्यूनं भवति। किन्तु मनुष्यगन्धर्वाणां तु तादृशसामर्थ्यं वर्तते, तादृशसाधनसम्पत्तिः तेषां वर्तते इत्यतः, द्वन्द्वप्रतिघातशक्तिः तेषाम् अतिशयिततया वर्तते इत्यतः ते उत्कृष्ट आनन्दं ते अनुभवितुं शक्नुवन्ति। अतः चित्तप्रसादः तेषां सुलभतया भवति। तत्प्रसादविशेषात्, तत्प्रसादविशेषात् तत् नाम तादृश प्रसादः, प्रसादो नाम विक्षेपराहित्यम् इत्यर्थः। मनसः चाञ्चल्यराहित्यं, विक्षेपराहित्यम्। अस्माकं तु विक्षेपः अत्यन्तं भवति, यतः अस्माकं तादृश अविद्या, विवेकः इत्यादयः बहवः नाम अत्यन्तम् अधिकतया वर्तन्ते। एतेषां तु न्यूनतया वर्तते। तादृशसामर्थ्यमस्ति एतेषाम् इति कृत्वा तेषां चित्तप्रसादः वर्तते। तादृशचित्तप्रसादविशेषात् सुखविशेषाभिव्यक्तिः भवति। यदा चित्ते प्रसन्ने सुखं तु अभिव्यज्यते एव, एवं खलु। सर्वदापि अस्माकं चित्तं यदा प्रसन्नं भवति तदानीम् अस्माकम् अन्तःकरणे विद्यमानः यः आनन्दप्रकाशः सः प्रकृष्टत्वं प्राप्नोति। तादृश आनन्दस्य अभिव्यक्तिः स्पष्टतया भवति। एवं पूर्वस्याः भूमेः उत्तरस्यां भूमौ प्रसादविशेषतः शतगुणेन आनन्दोत्कर्षः उपपद्यते। एवं पूर्वस्याः भूमेः अर्थात् पूर्वम् इतः अग्रे बहूनां तत्र आनन्दस्य उत्कर्षः उच्यते। तत्र अग्रिमभूमिषु उत्तरस्यां भूमौ
भूमेः अपेक्षया चित्तप्रसादविशेषः उत्कृष्टः भवति इत्यतः आनन्द उत्कर्षः अपि अनुभूयते। तथा च उत्तरस्यां भूमौ प्रसादविशेषतः शतगुणेन आनन्दोत्कर्षः उपपद्यते। प्रथमं तु अकामहतग्रहणं मनुष्यविषयभोगकाम अनभिहतस्य श्रोत्रियस्य मनुष्यानन्दात् शतगुणेन आनन्दोत्कर्षः मनुष्यगन्धर्वेण तुल्यः वक्तव्यः इत्येवमर्थम्। तत्र पश्यन्तु, मन्त्रे पश्यन्तु, ते ये शतं मानुषा आनन्दाः स एको मनुष्यगन्धर्वाणाम् आनन्दः श्रोत्रियस्य च अकामहतस्य इति इदानीम् एकं विशेषणं योजितम्। शतं मानुष आनन्दसमः भवति कः? अकामहतस्य श्रोत्रियस्य मनुष्यगन्धर्वस्य एकस्य आनन्दः इति। केवल मनुष्यगन्धर्वस्य न, श्रोत्रियः अपि स्यात्, अकामहतः अपि स्यात्। इदानीं प्रश्नः, किमर्थम् इदं विशेषणं पूर्वं नासीत्? यथा मानुषानन्दस्य तत्र विवरणं कृतं, तदानीं श्रोत्रियस्य च अकामहतस्य इति सर्वत्र इतः परं श्रूयते। सर्वत्रापि श्रोत्रियस्य च अकामहतस्य इति, श्रोत्रियस्य च अकामहतस्य इति विशेषणम् अग्रे उत्तरोत्तरभूमिषु सर्वत्र श्रूयते। प्रथमपर्याये तन्नास्ति। कुतः इति प्रश्नः। तदानीमुच्यते प्रथमं तु अकामहत अग्रहणं। किमर्थम् अकामहतः इति ग्रहणं न कृतम्? मनुष्यविषयभोगकाम अनभिहतस्य श्रोत्रियस्य मनुष्यानन्दात् शतगुणेन आनन्दोत्कर्षः मनुष्यगन्धर्वेण तुल्यो वक्तव्यः इत्येवमर्थम्। अर्थात् तत्र पूर्वं प्रथमं तु अकामहत अग्रहणम्, अकामहत श्रोत्रियत्वम्, अकामहतत्वम् इत्यादिकं तत्र न श्रुतं। कुतः? मनुष्यविषयभोगकाम अनभिहतस्य, मनुष्यैः ये ये विषयाः भुज्यन्ते तद्विषयकभोगकाम अनभिहतस्य, नाम तादृश मनुष्य जन्मनि अथवा मानुषानन्द अनुभवे यस्य इच्छा न भवति, नाम सः अकामहतः स्यात्, तस्य एकस्य आनन्दस्य समः भवति मनुष्यगन्धर्वाणाम् आनन्दः इति प्रदर्शयितुम्। अर्थात् इतः परम् उत्तरोत्तरभूमिषु आनन्दस्य प्रकर्षः प्रदर्श्यते। स च आनन्दप्रकर्षः किन्निमित्तः इति चेत् तत्पूर्वपूर्वतनभूमिषु अनुभूयमाने आनन्दे तस्य अग्रिमभूमौ यः प्रकर्षः उच्यते तस्य पूर्वपूर्वतनभूमिषु अनुभूयमान आनन्दे इच्छा न स्यात्, तदानीम् उत्तरोत्तरभूमिषु उत्कृष्टत्वम् अनुभूयते। अर्थात् मनुष्यगन्धर्वभूमौ अनुभूयमानः यः अनुभवति आनन्दं, तस्य उत्कृष्टत्वं कदा उच्यते इति चेत् स्वपूर्वतनभूमिषु अनुभूयमान आनन्दे तस्य इच्छा न स्यात् इत्यर्थः। तथा च उत्तरोत्तरभूमिषु सर्वत्र एवमेव, पूर्वपूर्वतनभूमिषु अनुभूयमाने आनन्दे तस्य इच्छा न स्यात् इति प्रदर्शयितुम्। तथा च मनुष्यानन्दः एव प्रथमः, ततः प्राक् किमपि नास्ति। तथा च मनुष्यानन्द भूमौ अनुभूयमान आनन्दे यस्य इच्छा न भवति, अपि च देवगन्धर्वः अस्ति, मनुष्यगन्धर्वः अस्ति, सः तस्य उत्कृष्टत्वं, तस्य एकस्य आनन्दस्य समः भवति शतं मानुष आनन्दाः इत्यर्थः। अतः प्रथमपर्याये तत्र अकामहतः इति विशेषणं न योजितमस्ति। प्रथमं तु अकामहत अग्रहणं काम अनभिहतस्य श्रोत्रियस्य मनुष्यानन्दात् शतगुणेन आनन्दोत्कर्षः मनुष्यगन्धर्वेण तुल्यः इति वक्तव्यः इत्येवमर्थम्। तथा च पूर्वतनभूमिषु अनुभूयमान आनन्दे यस्य इच्छा न वर्तते, तादृशः मनुष्यगन्धर्वोऽपि यश्च वर्तते, तस्य एकस्य आनन्दस्य समः भवति कः? शतं मानुषानन्दाः समः भवन्ति। साधुयुवाध्यायकः इति श्रोत्रियत्व औरजनत्वे गृह्येते। अर्थात् पूर्वं तत्र केवलं किं नोक्तम्? अकामहतत्वविशेषणं नोक्तम्, श्रोत्रियत्वं तु उक्तम्। श्रोत्रियत्वं तत्र कुत्र उक्तं? तदुच्यते साधुयुवा इत्यनेन, साधुयुवाध्यायकः इत्यत्र श्रोत्रियत्वम् अव्रजनत्वं च उक्तम्। श्रोत्रियत्वम् अव्रजनत्वं च तत्र साधुपदात् यथोक्तकारित्वम् अव्रजनत्वं गृह्यते।
यथोक्तकारित्वं पूर्वमुक्तं साधुत्वम् अनन्तरं नाम तस्य अतिक्रान्तमर्यादत्वशङ्का नास्ति इत्यर्थः नाम यथा वदति तथा करोति सः इति साधु इति शब्दस्य अर्थः उक्तः अनन्तरम् अध्यायकः इत्यपि विशेषणं मानुषानन्दस्य विवरणसमये उक्तमासीत् तेन पदेन श्रोत्रियत्वं गृह्यते अध्यायकः नाम श्रोत्रियः इति अर्थः अतः श्रोत्रियत्वम् इति विशेषणं पूर्वस्मिन् पर्याये स्वीकृतमासीत् एवमेव साधुत्वमपि पूर्वस्मिन् पर्याये स्वीकृतमासीत् किन्तु केवलम् अकामः तत्त्वमिति यत् विशेषणं तन्न स्वीकृतं कुतः यतः तत् प्रथमः आनन्दः तत्र आनन्दस्य इच्छा भवत्येव किन्तु यदि अग्रिमपर्यायः वक्तव्यः तदानीं पूर्वतनपर्याये विद्यमान आनन्दानुभवे इच्छा यदि नास्ति तर्हि अग्रिमपर्याये तस्य आनन्दस्य उत्कृष्टता अनुभूयते इति कृत्वा तत् अकामः तत्त्वमिति एकं विशेषणं परित्यज्य अन्यानि विशेषणानि तत्र उक्तानि इति ते हि अविशिष्टे सर्वत्र नाम श्रोत्रियत्वम् अनन्तरं साधुत्वम् एतद्द्वयं तु सर्वेषु पर्यायेषु समानं वर्तते अकामः तत्त्वं तु विषयोत्कर्ष अपकर्षतः सुखोत्कर्ष अपकर्षाय विशेष्यते अकामः तत्त्वम् इति यद्वर्तते तस्य कश्चन विशेषो वर्तते कुतः तत् वेरियेबल् इत्युच्यते खलु वेरियेबल् नाम तस्य तरतमभावः अस्ति अकामः तत्त्वम् इत्यस्य अतः अकामः तत्त्वं विषय उत्कर्ष अपकर्षतः सुखोत्कर्ष अपकर्षाय विशेष्यते विषय उत्कर्ष अपकर्षतः मानुषानन्दस्य यः विषयः तदपेक्षया मनुष्यगन्धर्वाणाम् आनन्दस्य यः विषयः तयोर्विषययोः तरतमभावः वर्तते तथा च तादृश उत्कर्ष अपकर्ष भावः अस्ति इति कृत्वा सुखोत्कर्ष अपकर्ष भावोऽपि वर्तते मनुष्यलोके अनुभूयमानस्य आनन्दस्य मनुष्यगन्धर्वाणां च यः आनन्दः तयोश्च उत्कर्ष अपकर्षः वर्तते इति कृत्वा तत्र अकामः तत्त्वविशेषणं यदस्ति तत् परिवर्त्यते नाम तत् सापेक्षमित्यर्थः तत् परिवर्तते इति कृत्वा इदं द्वयं तु न परिवर्तते किं तत् श्रोत्रियत्वम् अव्रजनत्वं चेति तदुभयं सर्वत्र पर्यायेषु समानम् अकामः तत्त्वं मात्रं सर्वत्र पूर्वपूर्वतन भूमिषु अनुभूयमान आनन्दे इच्छाभावः इति अर्थं स्वीकृत्य अकामः तत्त्वम् इति स्वीकर्तव्यं नाम उत्तरभूमिषु अनुभूयमाने आनन्दे तस्य इच्छा भवति सर्वथा इच्छा नास्ति इति न अतः तत्र समत्वं नास्ति सर्वपर्यायेषु समत्वं न उत्तरोत्तरभूमिषु अनुभूयमान आनन्दे इच्छावत्वं पूर्वपूर्वभूमिषु अनुभूयमान आनन्दे अनिच्छात्वम् इति तस्य अर्थः इति कृत्वा तत् परिवर्तते इत्यतः तत्तु न समानं भवति अन्यदुभयं तु समानं भवति इति कृत्वा प्रथमपर्याये अकामः तत्त्वमिति विशेषणं न प्रयुक्तम् अकामः तत्त्वं तु विषयोत्कर्ष अपकर्षतः सुख उत्कर्ष अपकर्षाय विशेष्यते अतः अकामः तत्त्वग्रहणं तद्विशेषतः शतगुणसुख उत्कर्ष अपकर्ष उपलब्धेः अकामः तत्त्वस्य परमानन्दप्राप्तिसाधनत्वविवर्धनार्थं व्याख्यातमन्यत् अन्यत् सर्वं व्याख्यातमस्ति इति उक्त्वा अग्रे गतं भाष्यकारैः मध्ये ये स्तराः आगताः यानि पदानि आगतानि पदानि नाम अवस्थाविशेषाः आगताः ताः सर्वाः अपि वयं श्वः पश्यामः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः रामकृष्णाय ते नमः।